ओम श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओम। अथ श्री बगलामुखी पञ्जरस्तोत्रम्। सूत उवाच। सहस्रादित्यस्कशं शिवं साम्बं सनातनं प्रणम्य नारदः प्राह विनम्रो नतकन्धरः। श्रीनारद उवाच। भगवं शाम्भ तत्त्वज्ञा सर्वदुःखापहारका श्रीमत्पीताम्बरा देव्याः पञ्जरं पुण्यदं शतां प्रकाशय विभो नाथ कृपां कृत्वा ममोपरि। यद्यहं तव पादाब्ज धूलिधूसरितो भवतु। ॐ अस्य श्रीमद्बगलामुखे पीताम्बराब्जरूपस्तोत्रमन्त्रस्य भगवान् नारदर्षिः अनुष्टुप्छन्दः जगद्वस्यकरी श्रीपीताम्बरा बगलामुखी देवता ह्लीं बीजं स्वाहा शक्तिः क्लीं कीलकं मम विपक्षपरसैन्यमन्त्रतन्त्र यन्त्रादिकृत्यक्षयार्थं श्रीमत्पीताम्बरा बगलामुखी देवता प्रीत्यर्थे च जपे विनियोगः। ऋष्यादिन्यासः। भगवान् नारदर्षये नमः। शिरसि अनुष्टुप्छन्दसे नमः। मुखे जगद्वस्यकरी श्रीपीताम्बरा बगलामुखी देवतायै नमः। हृदये ह्लीं बीजाय नमः। दक्षिणस्तने स्वाहा शक्त्यै नमः। वामस्तने क्लीं कीलकाय नमः। नाभौ मम विपक्षपरसैन्यमन्त्रतन्त्रयन्त्रादिकृत्यक्षयार्थं श्रीमत्पीताम्बरा बगला देव्याः प्रीतये जपे विनियोगः। करसस्फुटेन करमूलेन करशुद्धिः हलामिति षड्दीर्घेन षड्गः। मूलेन व्यापकन्यासं कुर्यात्। हलां अङ्गुष्ठाभ्यां नमः। ह्लीं तर्जनीभ्यां स्वाहा। हुलुं मध्यमाभ्यां वषट्। हलैं अनामिकाभ्यां हुं। हलौं कनिष्ठिकाभ्यां वौषट्। हलः करतलकरपृष्ठाभ्यां फट्। अङ्गन्यासः। हलां हृदयाय नमः। ह्लीं शिरसे स्वाहा। हुलुं शिखायै वषट्। हलैं कवचाय हुं। हलौ नेत्रत्रयाय वषट्। हलः अस्त्राय फट्। व्यापकन्यासः। ॐ ह्लीं अङ्गुष्ठाभ्यां नमः। ॐ बगलामुखी तर्जनीभ्यां स्वाहा। ॐ सर्वदुष्टानां मध्यमाभ्यां वषट्। ॐ वाचं मुखं पदं स्तम्भय अनामिकाभ्यां हुं। ॐ जिह्वां केलय कनिष्ठिकाभ्यां वौषट्। ॐ बुद्धिं विनाशय ह्लीं ॐ स्वाहा करतलकरपृष्ठाभ्यां फट्। अङ्गन्यासः। ॐ ह्लीं हृदयाय नमः। ॐ बगलामुखी शिरसे स्वाहा। ॐ सर्वदुष्टानां शिखायै वषट्। ॐ वाचं मुखं पदं स्तम्भय कवचाय हुं। ॐ जिह्वां कीलय नेत्रत्रयाय वषट्। ॐ बुद्धिं विनाशय ह्लीं ॐ स्वाहा अस्त्राय फट्। ध्यानम्। मध्ये सुताब्धिमणिमण्डपरत्नवेद्यां सिंहासनोपरिगतां परिपीतवर्णां पीताम्बराभरणमाल्यविभूषिताङ्गां देवीं स्मरामि धृतमुत्करवैरिजिह्वाम् इति ध्यात्वा मनसा सम्पूज्य योनिमुद्राम् एवं मुद्गरमुद्रां प्रदर्शय। ऋष्यादिन्यासं कृत्वाब्जरं न्यस्येत्। श्री पीताम्बरायै नमः। लं पृथिव्यात्मकं गन्धं परिकल्पयामि। श्री पीताम्बरायै नमः। हं। आकाशात्मकं पुष्पं परिकल्पयामि। श्री पीताम्बरायै नमः। यं वायव्यात्मकं धूपं परिकल्पयामि। श्री पीताम्बरायै नमः। वं अमृतात्मकं नैवेद्यं परिकल्पयामि। अथ पञ्जरस्तोत्रम्। श्री शिव उवाच। पञ्जरं तत्प्रवक्ष्यामि देव्याः पापप्रणाशनं। यं प्रविश्य च बाधन्ते बाणैरपि नराः क्वचित्। ॐ ऐं ह्लीं श्रीं श्रीमत्पीताम्बरा देवी बगला बुद्धिवर्धिनी पातु मा मनिषं साक्षात् सहस्रार्कसमुद्युतिः। ॐ ऐं ह्लीं श्रीं शिखादिपादपर्यन्तं वज्रपञ्जरधारिणी ब्रह्मास्त्रसंज्ञाया देवी पीताम्बरा विभूषिता। ॐ ऐं ह्रीं श्रीं श्रीबगलाह्यवत्वत्र चोर्ध्वभागं महेश्वरी कां कासा कला पातु बगला शास्त्रबोधिनी। ॐ ऐं ह्लीं श्रीं पीताम्बरा सहस्राक्षा ललाटं कामितार्थदा पातु मां बगला नित्यं पीताम्बरसुधारिणी। ॐ ऐं ह्लीं श्रीं कर्णयोश्चैव युगपदातिरत्नप्रपूजिता पातु मां बगला देवी नासिकां मे गुणाकरा। ॐ ऐं ह्लीं श्रीं पीतपुष्पैः पीतवस्त्रैः पूजिता वेददायिनी पातु मां बगला नित्यं ब्रह्मविष्णुवादिसेविता। ॐ ऐं ह्लीं श्रीं पीताम्बरा प्रसन्नास्य नेत्रयोर्युगपद्भ्रुवौ पातु मां बगला नित्यं बलदा पीतवस्त्रधृक्। ॐ ऐं ह्लीं श्रीं अधरोष्ठौ तथा दन्तान् जिह्वाञ्च मुखगां मम पातु मां बगला देवी पीताम्बरसुधारिणी। ॐ ऐं ह्लीं श्रीं गले हस्ते तथा बाह्वोः युगपद्बुद्धिदासतां पातु मां बगला देवी दिव्यस्रगनुलेपना। ॐ ऐं ह्रीं श्रीं हृदये च स्तनेनाभौ करावपि कृशोदरी पातु मां बगला नित्यं पीतवस्त्रघनावृता। जङ्घायाञ्च तथा चोर्वोर्गुल्भयोश्चातिवेगिनी अनुक्तमपि यत्स्थानं त्वक्केशनखलोमकम् अस्पृंसं तथा स्थेने सन्धयश्चापि मे परा ताः सर्वा बगला देवी रक्षेन्मे च मनोहरा। फलश्रुतिः इत्येतद्वरदं गोप्यं कलावपि विशेषतः पञ्जरं बगला देव्याः घोरदारिद्र्यनाशनं। पञ्जरं यः पठेत् भक्त्या स विघ्नैर्नाभिभूतये अव्याहतगतिश्चास्या ब्रह्मविष्ण्वादिसत्पुरे स्वर्गे मर्त्ये च पाताले नारयस्तं कदाचन न बाधन्ते नरव्याघ्रं चरस्थं कदाचन। अतो भक्तैः कौलिकैश्च स्वरक्षार्थं सदैव हि पठनीयं प्रयत्नेन सर्वानर्थविनाशनं महादारिद्र्यशमनं सर्वमाङ्गल्यवर्धनं विद्याविनयसत्सौख्यं महासिद्धिकरं परम्। इदं ब्रह्मास्त्रविद्यायाः पञ्जरं साधुगोपितं पठेत् स्मरेत् ध्यानसंस्थः स जयेन्मरणं नरः। यः पञ्जरं प्रविश्यैव मन्त्रं जपति वै भुवि कौलिको कौलिको वापि व्यासवद्विचरेद्भुवि चन्द्रसूर्यसमो भूत्वा वसेत्कल्पायुतं दिवि। श्रीसूत उवाच। इति कथितमशेषं श्रेयसामादिबीजं भवशतदुरितघ्नं ध्वस्तमोहान्धकारं स्मरणमतिशयेन प्राप्तिरेवात्र मर्त्यः। यदि विशति सदा वै पञ्जरं पण्डितः स्यात्। इति श्री परमरहस्यातिरहस्ये श्रीपीताम्बरापञ्जरस्तोत्रं सम्पूर्णं। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ॐ नमः शिवाय।